इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य उक्तं यत् महती वैश्विक अनिश्चिततासु भारतम् अभूतपूर्वं निश्चिततायाः चरणं साक्ष्यं करोति यत् पूर्वं न दृष्टमिति। राजकोट नगरे कच्छ सौराष्ट्र प्रदेशयोः कृते द्विदिवसीय वाइब्रेंट गुजरात क्षेत्रीय सम्मेलनस्य उद्घाटनानन्तरं श्रीमोदी सम्बोधयन् आसीत्। प्रधानमन्त्री नरेन्द्रमोदी नागरिकैः एकत्रीभूय देशस्य विभाजनार्थं षड्यन्त्रं कुर्वाणः सर्वासां शक्तीनां पराजेतुम् आहूतवान्। सामाजिकान्तर्जालीयेन मञ्चेन एक्स इत्यनेन स्वस्य दोषः अङ्गीकृतः, अपि च एक्स इत्यनेन उक्तं यत् ते प्रवर्त्यमानेन विधिना विनियमैः च कार्यं करिष्यन्ति। गुजरातस्य वडोदरानगरे तिसृणाम् एकदिवसीय क्रिकेट श्रृङ्खलायां प्रथमायां स्पर्धायां भारतस्य सम्मुखे एकोत्तरत्रिशत धावनाङ्कानां लक्ष्यं समुपस्थापितम्। महिला प्रीमियर लीग क्रिकेट क्रीडायाम् अद्य सायंकाले नवी मुम्बई नगरस्य डॉक्टर DY पाटिल क्रीडा अकादम्यां दिल्ली कैपिटल दलं गुजरात जॉयंट्स दलं सम्मुखीकरिष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य उक्तं यत् महती वैश्विक अनिश्चिततासु भारतम् अभूतपूर्वं निश्चिततायाः चरणं साक्ष्यं करोति यत् पूर्वं न दृष्टमिति। राजकोट नगरे कच्छ सौराष्ट्र प्रदेशयोः कृते द्विदिवसीय वाइब्रेंट गुजरात क्षेत्रीय सम्मेलनस्य उद्घाटनानन्तरं श्रीमोदी सम्बोधयन् आसीत्। सः अवदत् यत् भारतं विकसितराष्ट्रं भवितुं द्रुतगत्या अग्रे गम्यमानः अस्ति। एतत् लक्ष्यं साधयितुं परिष्काराः महत्वपूर्णां भूमिकां निर्वहन्ति। प्रधानमन्त्री भारते सौराष्ट्र कच्छ प्रदेशयोः च निवेशं कर्तुम् उद्योगनेतृभ्यः आग्रहम् अकरोत्। निवेशनार्थम् इदमेव उचितः समयः इति वर्णितवान्। अस्मिन् अवसरे प्रधानमन्त्रिणा सौराष्ट्रस्य सप्तमण्डलेषु 13 नूतनानि ग्रीनफील्ड स्मार्ट इंडस्ट्रियल एस्टेट क्षेत्राणि उद्घाटितानि। सहैव राजकोट नगरे विशिष्टस्य चिकित्सा उपकरण उद्यानस्य उद्घाटनम् अपि कृतम्। जनसमूहं सम्बोधयन् प्रधानमन्त्रिणा उक्तं यत् अद्य वाइब्रेंट गुजरात शिखर सम्मेलनं वैश्विक वृद्धेः, अन्ताराष्ट्रिय सहयोगस्य, सहभागित्वस्य च सुदृढः मञ्चः अभवत्। आज ये समिट इन्वेस्टमेंट से भी आगे बढ़कर ग्लोबल ग्रोथ, इंटरनेशनल कोऑपरेशन और पार्टनरशिप का एक मजबूत प्लेटफॉर्म बन गई है। बीते सालों में ग्लोबल पार्टनर्स की संख्या लगातार बढ़ती गई है और समय के साथ ये समिट इंक्लूजन का भी बहुत बड़ा उदाहरण बन गई है। यहाँ कॉरपोरेट ग्रुप के साथ साथ कोऑपरेटिव्स, MSMEs, स्टार्टअप, मल्टीलेटरल और बायलेटरल संगठन, इंटरनेशनल फाइनेंशियल इंस्टीट्यूशंस सभी एक साथ संवाद करते हैं, चर्चा करते हैं, गुजरात के विकास के साथ कंधे से कंधा मिलाकर चलते हैं। अस्मिन् अवसरे भारतीय कोट्यधिपति व्यवसायी तथा च रिलायंस इंडस्ट्रीज लिमिटेड इत्यस्य अध्यक्षः प्रबन्धनिदेशकः च मुकेश अम्बानी गांधीनगरे वाइब्रेंट गुजरात इत्यस्य 20 वर्षाणां सफलतायाः स्मरणार्थम् आयोजिते सम्मेलने भागग्रहणाय कृतज्ञतां प्रकटितवान्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः प्रशंसां कुर्वन् सः अवदत् यत् स्वतन्त्रभारतस्य इतिहासे कदापि देशेन साम्प्रतिक आशां चैतन्यं च न दृष्टमिति। भारतीय कोट्यधिपति व्यवसायी तथा विल्स्पन् वर्ल्ड इत्यस्य संस्थापकः अध्यक्षः च बालकृष्ण गोपी राम गोयङ्कावर्यः अधोरेखितवान् यत् कच्छ प्रदेशः विश्वस्य बृहत्तमायै गृहवस्त्रसंस्थायै प्रसिद्धः भविष्यति। तेन गुजरातस्य मुखं नवीनीकर्तुं प्रधानमन्त्रिणः प्रयत्नान् दूरदृष्टिं नेतृत्वं च प्रशंसितम्। अस्माकं संवाददात्रानुसारं सम्मेलनं कच्छ सौराष्ट्र प्रदेशयोः कृते मञ्चरूपेण कार्यं करोति, यत्र मोरबी नगरे सेरेमिक्स, राजकोट नगरे अभियान्त्रिकी, समुद्रतटस्य पार्श्वे विस्तृतानि नौकाश्रयानि, रसद सम्पर्कजालम् इत्यादीनि महत्वपूर्णानि क्षेत्राणि लक्ष्यीकृतानि सन्ति। वैश्विक सहभागित्वस्य प्राधान्यता अस्ति, यस्मिन् जापानदेशः, दक्षिणकोरियादेशः, रवाण्डादेशः, यूक्रेनदेशः च हरित ऊर्जायाः, पेट्रोरसायनस्य, कृषिसंस्करणस्य च अवसरान् अन्वेष्टुं सहभागी देशरूपेण भागं गृहीतवन्तः। इतः पूर्वं गुजरात राज्यस्य यात्रायाः द्वितीये दिवसे प्रधानमन्त्री नरेन्द्रमोदी अद्य अपराह्णे राजकोट नगरे वाइब्रेंट गुजरात ट्रेड एक्जिबिशन इत्यस्य उद्घाटनं विहितवान्।
18,000 वर्गमीटरमितस्य विशालक्षेत्रे प्रसारिता एषा भव्यप्रदर्शनी विकासनवीनीकरणस्य च जीवन्तम् उदाहरणमस्ति। कृषिः, खाद्यप्रसंस्करणं, मत्स्यपालनं, रक्षा, ऊर्जा, पेट्रोकेमिकल्स्, लॉजिस्टिक्स् चेत्यादिषु क्षेत्रेषु स्व अत्याधुनिकक्षमतानां प्रदर्शयितुं 400तः अधिकाः प्रदर्शकाः नगरे एकत्रिताः सन्ति। एतदतिरिच्य टोरेंट पावर लिमिटेड, कोसोल, अडानी ग्रीन, एसआर ग्रुप चेत्यादयः समवायाः सम्मिलिताः सन्ति। अद्य प्रातः प्रधानमन्त्री नरेन्द्र मोदी सोमनाथ मण्डलस्य प्रभासपाटन क्षेत्रे ऐतिहासिके सोमनाथ स्वाभिमान पर्वे भागं गृहीतवान्। अस्मिन् अवसरे श्रीमोदी भव्यशौर्ययात्रायाः नेतृत्वं कृतवान्। सोमनाथ मन्दिरस्य रक्षणं कुर्वन्तः असंख्ययोद्धानां कृते श्रद्धाञ्जलिं समर्पयितुम् 8,100 संख्यकानाम् अश्वानां शोभायात्रा आयोजिता। आदेशात् सहस्राधिकाः श्रद्धालवः अस्यां शोभायात्रायां भागं गृहीतवन्तः। अस्मिन् अवसरे एकां जनसभां सम्बोधयता प्रधानमन्त्री नरेन्द्र मोदी नागरिकैः एकत्रीभूय देशस्य विभाजनार्थं षड्यन्त्रं कुर्वाणः सर्वासां शक्तीनां पराजयितुम् आहूतवान्। वो ताकतें मौजूद है, पूरी तरह सक्रिय है, जिन्होंने सोमनाथ पुनर्निर्माण का विरोध किया और इसलिए हमें ज्यादा सावधान रहना है। हमें खुद को शक्तिशाली बनाना है, एकजुट रहना है, ऐसी हर ताकत को हराना है जो हमें बांटने की साजिशें रच रही है। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् श्रीमद्विजयरत्नसुन्दरसूरीश्वरजी महाराज्ञा ज्ञानं केवलं पुस्तकेषु एव सीमितं न कृतम्, अपि तु स्वस्य जीवने तत् प्रदर्शितं। सः अन्यान् अपि एवं कर्तुं प्रेरयत्। आध्यात्मिक गुरुः जैन भिक्षु च श्रीमद्विजयरत्नसुन्दरसूरीश्वरजी महाराज्ञः 500तमस्य पुस्तकस्य विमोचने स्वस्य चलच्चित्रसन्देशे श्रीमोदी अवदत् यत् तस्य व्यक्तित्वम् आत्मनियन्त्रणस्य, सरलतायाः, स्पष्टतायाः च अद्भुतं मिश्रणम् अस्ति इति। महाराज साहब ने ज्ञान को सिर्फ ग्रंथों तक सीमित नहीं रखा है, बल्कि जीवन में उतार कर दिखाया है, औरों को भी जीवन में उतारने के लिए प्रेरित किया है। उनका व्यक्तित्व संयम, सरलता और स्पष्टता का अद्भुत संगम है। सामाजिकान्तर्जालीयेन मञ्चेन एक्स इत्यनेन स्वस्य दोषः अङ्गीकृतः, अपि च तस्य विषयवस्तु मितव्ययमानकेषु न्यूनता अङ्गीकृता। सर्वकारीयस्रोताः सूचितवन्तः यत् एक्स इत्यनेन उक्तं यत् ते प्रवर्त्यमानेन विधिना विनियमैः च कार्यं करिष्यन्ति। सूचनाप्रसारणमन्त्रालयेन एक्स इत्यस्मै सञ्चेतनाप्रदानानन्तरम् एषा समस्या प्रकाशिता अभवत्। बांग्लादेशे अन्यः एकः हिन्दुयुवकः मृतः, येन धार्मिकाल्पसंख्यकानां विरुद्धं हिंसायाः चिन्ताधिका अभवत्। सुनमगञ्जस्य डेराई उपमण्डले अवैतनिक मोबाइल देय ऋणमूल्यानां विवादस्य अनन्तरं शुक्रवासरे सिलहटनगरस्य एकस्मिन् चिकित्सालये विषमसेवनानन्तरं 29-वर्षीयस्य जॉय महापात्रायाः मृत्युः अभवत्। जॉय इत्यस्य परिवारेण आरोपितं यत् बुरहानपुर ग्रामस्य आपणिकेन अमीरुल इस्लामेन क्रेडिट इति माध्यमेन कृतस्य देयराशिखण्डस्य विलम्बे सः ताडितः, अपमानितः च। केन्द्रीय गृहमन्त्री अमित शाह तिरुवनन्तपुरम नगरे आगामी नगरपालिका निर्वाचनमाधृत्य मिशन 26-2000 इत्यस्य लोकार्पणं विहितवान्। सः उक्तवान् यत् भारतीय जनता पार्टी इति दलं विकसितकेरलस्य निर्माणार्थं कार्यं कुर्वदस्ति। अस्य दलस्य उद्देश्यं राज्यभाजपेति दलस्य सत्तायाः शासनं वर्तते। तिरुवनन्तपुरम नगरे नगरपालिका निर्वाचने निर्वाचितानां भाजपा सदस्यानां राज्यसम्मेलने सः अवदत् यत् विकसितभारतस्य मार्गः विकसितकेरलात् अग्रे सरति। पुरुष क्रिकेट क्रीडायां न्यूजीलैंड दलेन गुजरातस्य वडोदरानगरे तृष्णाम् एकदिवसीय क्रिकेट शृङ्खलायाः प्रथमायां स्पर्धायां भारतस्य सम्मुखे 1,300 धावनाङ्कानां लक्ष्यं समुपस्थापितम्। न्यूजीलैण्डदेशः निर्धारित 15 क्षेपकचत्रेषु 8 स्तोभानां हानौ 300 धावनाङ्कानि समर्जितानि। महिला प्रीमियर लीग क्रिकेट क्रीडायाम् अद्य सायङ्काले नवी मुम्बई नगरस्य डॉक्टर DY पाटिल क्रीडा अकादम्यां डेल्ली कैपिटल्स दलं गुजरात जॉयंट्स दलं सम्मुखीकरिष्यति। क्रीडा सायं 7:30 आरब्धा भविष्यति इति वार्ताः।